शुरू व्हायची की श्री दुर्गायै नमः। प्रथमोऽध्यायः विनियोगः। सप्तशती के प्रथम चरित्र का पाठ प्रारंभ करने से पूर्व सर्वप्रथम अपने दाहिने हाथ में जल लेकर विनियोग करें। ओम प्रथम चरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छंदः नंदा शक्तिः रक्तदंतिका बीजम् अग्निस्तत्त्वम् ऋग्वेदः स्वरूपम् श्री महाकाली प्रीत्यर्थे प्रथम चरित्र जपे विनियोगः। जल को भूमि पर छोड़ दे और प्रथम चरित्र का पाठ प्रारंभ करें। ध्यानम् ओम खड्गं चक्र गदेशु चाप परिघां शूलं भूषोण्डिं शिरः शंखं संदधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौस्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। ॐ नमश्चण्डिकायै। ओम ऐं मार्कण्डेय उवाच सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद् गततो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवेः स्वारोचिषेऽन्तरे पूर्वं चैत्रवंश समुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्राणि वौरसान् बभूवुः शत्रवो भूपाः कोला विध्वंसिनिस्तदा तस्य तैरभवद्युद्धा मतिप्रबलदण्डिनः न्यूनैरपि सतैर्युद्धे कोला विध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वपुरे ततः सतो मृगया व्याजेन हृतस्वाम्यः स भूपतिः एकाकी हयमारुह्य जगाम गहनं वनं स तत्राश्रममद्राशीद् द्विजवर्यस्य मेधसः प्रशान्तश्वापदाकीर्णं मुनिशिष्योपशोभितं तस्थौ कञ्चित्सकालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरन् तस्मिन् मुनिवराश्रमे सोचिन्तयत्तदा तत्र मम त्वाकृष्टचेतनः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तद् मद्भृत्यैस्तैरसद्वृत्तैर्धर्मतः पाल्यते न वा न जाने सप्रधानो मे शूरहस्ति सदा मदः मम वैरिवशं यातः कान् भोगानुक्लप्स्यते ये ममानुगता नित्यं प्रसाद धन भोजनेः अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहित्कृताम् असम्यग् व्ययशीलस्तैः कुर्वद्भिः सततं व्ययं सञ्चितः सोति दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्श सः सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेत्रकः सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्ण्यवचस्तस्य भूपतेः प्रणयोदितिं प्रत्युवाच सतं वैश्यः प्रस्त्रया वनतो नृपं वैश्य उवाच समाधिर्नां वैश्योः मुत्पन्नौ धनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभाद् साधुभिः विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनं वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वृत्ता दुर्वृत्ताः किं नु मे सुताः राजोवाच यैर्निरस्तो भवाल्लुब्धैः पुत्रदारादिभिर्धनैः
तेषु किं भवतः स्नेहमनुबध्नाति मानसं। वैश्य उवाच एवमेतद्यदा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः। यः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पति स्वजनहार्दं च हार्दितेष्वेव मे मनः। किमेतन्नाभिजानामि जानन्नपि महामते यत् प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु। तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं यन्न मनस्तेष्व प्रीतेषु निष्ठुरम्। मार्कण्डेय उवाच ततस्तौ सहितौ विप्र तं मुनिं समुपस्थितौ समाधिर्नाम वैश्यौ स च पार्थिव सत्तमः। कृत्वा तोतौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ कथाश्चित् चक्रतुर्वैश्य पार्थिवौ। राजोवाच भगवन् स्वामहं प्रष्टुमिच्छाम्येकं वदस्व दुःखायन्ते मनसः स्वचित्ता यत्ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा। अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः स्वजनेन च सन्तक्तस्तेषु हार्दि तथाप्यति। एवमेष तथाहं च द्वावप्यत्यन्तु दुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ। तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता। ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभाग याति चैवं पृथक् पृथक्। दिवान्धाः प्राणिनः केचित् रात्रावन्धास्तथा परे केचित् दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः। ज्ञानिनो मनुजः सत्यं किन्तु ते न हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षी मृगादयः। ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत् तथोभयोः। ज्ञानेऽपि सति पश्यैतान् पतङ्गञ्छावचञ्चुषो कणमोक्षादृतान् मोहान् पीड्यमानानपि शुधा। मानुषा मनुजव्याघ्र साभिलाषः सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि। तथापि ममतावर्ते मोहर्गते निपातिताः महामाया प्रभावेण संसार स्थितिकारिणा। तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चेषा तया सम्मोह्यते जगत्। ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छते तया विसृज्यते विश्वं जगदेतच्चराचरम्। सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर् हेतुभूता सनातनी। संसार बंधु हेतुश्च सैव सर्वेश्वरेश्वरी। राजोवाच भगवन् काहि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विज। यत्प्रभावा च सा देवी यस्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि तत्तो ब्रह्मविदां वर। ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम। देवानां कार्यसिद्ध्यर्थ माविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते। योगनिद्रां यदा विष्णुर्जगत्येकार्णवीकृते आस्तिर्यशेषमभजत् कल्पान्ते भगवान् प्रभुः। तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ। सनाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनं तुष्टावयोगनिद्रां तामेकाग्रहृदयस्थितः। विबोधनार्थाय हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णो रतुलां तेजसः प्रभो। ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारः स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः। त्वमेव संध्या सावित्री त्वं देवी जननी परा
त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमस्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं हृत्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस् त्वं शान्तिः शान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणा भुषुण्डी परिघायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्तुति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचित् वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्सृष्टा जगत्पात्यतियो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः विष्णोः शरीरग्रहण महिमाशान एव च कारितास्ते यतो कस्त्वां कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः स्वरैरुदारैर्देवि संस्तुता मोहयेतौ दुराधर्षा वसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहु हृदयेभ्यस्तथो रसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवे हि शयनात् ततः स ददृशे च तौ मधुकैटभौ दुरात्माना वति वीर्य पराक्रमौ क्रोधरक्तेषणावत्तुं ब्रह्माणं जनितोद्यमौ समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरिः पंचवर्षसहस्राणि बाहुप्रहरणौ विभुः तावप्यति बलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरस्मत्तौ प्रियतामिति केशवम् श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम वध्यावुभावपि किमन्येन वरेणात्र एतावद्धीवृतं मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यां गतितो भगवान् कमलेशणः आवां जहीन यत्रोर्वी सलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैचिन्ने जघने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ॐ इति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये मधुकैटभवधो नाम प्रथमोऽध्यायः। द्वितीयोऽध्यायः विनियोगः। सप्तशती के मध्यम चरित्र का पाठ प्रारंभ करने से पूर्व सर्वप्रथम अपने दाहिने हाथ में जल लेकर विनियोग करें। ओम मध्यम चरित्रस्य विष्णुर्ऋषिः महालक्ष्मीर्देवता ऊष्णिच्छन्दः शाकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदः स्वरूपं श्री महालक्ष्मी प्रीत्यर्थम मध्यम चरित्र जपे विनियोगः। जल को भूमि पर छोड़ दें और मध्यम चरित्र का पाठ प्रारंभ करें। ध्यानम ओम अक्षस्त्रपरशुं गदेषु कुनिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नाननां सेवे सैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम्। ॐ ह्रीं ऋषिरुवाच देवासुरमभूत्युत्तम पूर्णमब्धशतं पुरा महिषे सुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवा निन्द्रो भून्महिषासुरः ततः पराजिता देवाः पद्मयोनिं प्रजापतिं
पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वज यथा वृत्तं तयोस्तद्वन् महिषासुरचेष्टितं त्रिदशाः कथयामास देवाभिभवविस्तरं सूर्येन्द्राग्निनिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान् निराकृतः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतद्वः कथितं सर्वा ममरारि विचेष्टितं शरणं वः प्रपन्नः स्मो वदस्तस्य विचिन्त्यताम् इत्थं निशम्य देवानां वञ्चासि मधुसूदनः चकार कोपं शम्भुश्च भ्रुकुटिकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदनात् ततः निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्थं तदभुन्नारी व्याप्तलोकत्रयं द्विषा यदभूच्छाम्भवं तेजस् तेन जायत तन्मुखं याम्येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चेन्द्रेण चाभवत् वारुणेन च जम्भूरो नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भूताः प्रजापत्येन तेजसा नयनत्रेतयं यज्ञे तथा पावकतेजसा भ्रुवौ च सन्धियोस्तेजः श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजो राशि समुद्भवां तां विलोक्य मुदं प्रापुर्मरा महिषार्दिताः शूलं शूलादिनिष्कृत्य ददौ तस्यै पिनाकदृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवाश्चापं बाणपूर्णे तथेषुधि वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामेरावतात् गजात् कालदण्डाद्यमो दण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुं समस्तरोमकूपेषु निजरश्मिन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलं क्षीरोदश्चामलं हार मजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नुपुरौ विमलौ तद्वद् ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चातिनिर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अम्लान् पङ्कजां मालां शिरस्योरसि चापराम् अददज्जलधिस्तस्यै पङ्कजं चातिशोभनं हिमवानवाहनं सिंहं रत्नानि विविधानि च ददाव शून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितं नागहारं ददौ तस्यै धत्तेयः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिताननादोच्चैः साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृष्णमापुरितं नभः अमायताति महता प्रतिशब्दो महानभूत् चुक्षुभुः सकलालोकाः समुद्राश्च च कम्पिरे चचालवसुधाचेलुः सकलाश्च महीधराः जयेति देवाश्च मुदा यश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धाखिल सैन्यास्ते समुत्तस्थोरुदायुधाः आह किमेतदिति क्रोधादा भाष्य महिषासुरः अभ्यधावत्तं शब्द मशेषैरसुरैर्वृतः
सददर्श ततो देवीं व्याप्तलोकत्रयां दिशा पादाक्रान्त्यानतभुवं किरीटोल्लिखिताम्बरां शोभिताशेषपातालां धनुर्जानी स्वनेन तां दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां ततः प्रवभृते युद्धं तया देव्या सुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्ते राधिपेतदिगन्तरं महिषासुरसेनानिश्चिक्षुराख्यो महासुरः युयुधे चामरश्चान्यश्चतुरङ्गबलान्वितः रथनामयुतः षड्भिः रुद्राख्यो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुतैर्शिलोमा महासुरः अयुतानां शतैः षड्भिर्भास्करो युयुधे रणे गजवाजी सहस्रौघैर्नेकैः परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन् युध्यत बिडालाख्यो युतानां च पञ्चाशद्भिरथायुतैः युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतशो रथनागभयैर्वृताः युयुधुः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा तत्राभून् महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तदा युयुधुः संयुगे देव्या खड्गैः परशुपट्टिसैः केचिच्च चिक्षिपुः शक्तिः केचित् पाशास्तथा परे देवीं खड्गप्रहारैस्तु तेतां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो धुतसटो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विवहुतासनः निःश्वासान् मुमुचेयांश्च युध्यमानारणेन्द्रिका स एव सद्यः सम्भूता गणाः सहस्रशः युयुधुस्ते परशुभिर्हिन्दिपालासि पट्टिशैः नाशयन्तो सुरगणान् देवी शक्त्युपगृह्णिताः अवादयन्त पटहान् गणाः शङ्खास्तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजधानमहासुरान् पातयामास चैवान्यान् घण्टासुरविमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यानकर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे विपोतिथानि पातेन गदया भूविशेरते वेमुश्च केचिद्रुधिरं मुसलेन भृशं हताः केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि निरन्तराः शरौघेण कृताः केचिद्रणाजिरे शेनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्दनाः केषाञ्चित् बाहुवश्चिन्नाश्चिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषा मन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुरूर्व्यां महासुराः एकबाहुवक्षीचरणाः केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः कबन्धा युयुधुर्देव्या गृहीत परमायुधाः नन्द्रतुश्च परे तत्र युद्धे तूर्यलयाश्रिताः कबन्धा छिन्न शिरसः खड्गसकृष्टिपाणयः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरथनागाश्वैर्पुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्रा भूत्स महारणः शोणितौघा महानद्यः वारणासुरवाजिनां शणेन तन्महासैन्य मसुराणां तथाम्बिका निन्ये क्षयं यथा वह्निस्तृणदारु महाचयम् सच सिंहो महानाद शरीरेभ्यो मरारीणा गणेश तैस्तत्र युद्धं महासुरैः यथैषां तुतुसुरदेवाः पुष्पवृष्टिमुचो दिवि ओम इति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये महिषासुर सैन्यवधूनां द्वितीयोऽध्यायः।
तृतीयोऽध्यायः ध्यानम् उद्यद्भानुसहस्रकान्तिवरुणा श्यामां शिरोमालिकाम् रक्तालिप्तपयोधरां जपवटीं विद्यां हस्ताब्जैर्दधतीं त्रिनेत्रविलसद् देवीं बद्धहिमांशुरत्नमुकुटां वन्दे रविन्दस्थिताम्। ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानिश्चिक्षुरः कोपाद्ययो योद्धुमथाम्बिकां स देवीं शरवर्षेण ववर्षकमरेसुरः यथा मेरुगिरिः शृङ्गं तोयवर्षेण तोयदः तस्य छित्त्वा ततो देवी लीलयेव सरोत्करान् जघान तुरगान् बाणैर्यन्तारं चैव वाजिनां जिच्छेद च धनुः सद्यो ध्वजं चाति समुच्छ्रितं विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः सच्छिन्न धन्वा विरथो हताशो हतसारथिः अभ्यधावत्तां देवीं खड्गचर्मधरो सुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघान भुजे सभ्ये देवीमप्यतिवेगवान् तस्याः खड्गो भुजं प्राप्य पफाल नृपनन्दन ततो जग्राह शूलं स कोपादरुणलोचनः चिक्षेप च ततस्तत्तु काल्यां महासुरः जाज्वल्यमानं तेजोभिः रविबिम्बमिमाम्बरात् दृष्ट्वा तदा पतञ्चूलं देवीं शूलममुञ्चता तच्छूलं शतधातेन नीतं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य च मोपतौ आजगाम गजारूढश्चामरस्त्रीशार्दनः शक्तिं मुमोचाथ देव्याम्बिकाकृतं ओङ्काराभिहतां भूमौ पातयामास प्रभां भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः जिक्षेप चामरः शूलं बाणैस्तदपि साक्षिणात् ततः सिंहः समुत्पत्य कुम्भान्तरे स्थितः युद्धेन युयुधे तेनोच्चैस्थितशारिणा युध्यमानौ ततस्तौ तु तस्मान्नागायुधातेति संरब्धौ रतिदारुणेः ततो वेगात्खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक् कृतम् उदग्रश्चरणे देव्या शीलावृक्षादिभिर्हतः दन्तमुष्टिफलैश्चैव करालश्च निपातितः देवी क्रुद्धा चूर्णयामास चोद्धतं भास्करं इन्द्रपालेन बाणैस्ताम्रं तथान्धकम् उग्रास्यमुग्रवीर्यं च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी बिडालस्यासि नाकायात् पातयामास वै शिरः दुर्धरं दुर्मुखं चोभौ शरीर्निन्येयमक्षयम् एवं संशीयमाणे तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् कांशचित्तुण्ड प्रहारेण खुरशेपे तथा परान् लाङ्गूलताडिताश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन काश्चित् परान् नादेन भ्रमणेन च न्यःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानीकमभ्यधावत सोऽसुरः सिंहं हन्तुं महादेव्याः कोपं चक्रे पशुम्बिका सोऽपि कोपान् महावीर्यः पुरशुणमहीतलः शृङ्गाभ्यां परतानुच्चाश्चिक्षेप च ननाद च वेगभ्रमणविक्षुण्णा महितस्य वशीर्यत् लाङ्गूलेन हतश्चाब्धिः प्लावयामास सर्वतः भूतशृङ्गविभिन्नाश्च खण्डं खण्डं ययुर्घनाः श्वासानिलास्ताः शतशो निपेतुर्नभसोचलाः इति क्रोधसमाध्मात मापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदा करो सा चित्वा तस्य वैपाशं तम्बबन्ध महासुरं तत्याजमाहिषं रूपं सोऽपि बद्धो महामृधे ततः सिंहो भवत्सद्यो यावत् तस्याम्बिका शिरः छिनत्ति तावत् पुरुषः खड्गपाणिरदृश्यत तत एवाशु पुरुषं देवि चिच्छेदसायकैः तं खड्गचर्मणा सार्धं ततः सोऽभून्महागजः करेण च महासिंहं
तं च कर्ष जगर्ज च कर्षतस्तु परं देवी खड्गेन निरक्रन्तता ततो महासुरो भूयो माहिषं वपुरा स्थितः तथैव शोभयामास त्रैलोक्यं सचराचरं ततः क्रुद्धा जगन्माता चण्डिका पानमुत्तमं पपौ पुनः पुनश्चैव जहासारुणलोचना ननर्द चासुरः सोऽपि बलवीर्यमदोद्धतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरान् सा च तान् प्रहीतास्तेन चूर्णयन्ती शरोत्करैः उवाच तं महोद्धूत मुखरागाकुलाक्षरम् देव्योवाच गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहं मया तवेह तैत्रैव गर्जिष्यन्त्याशु देवताः ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् ततः सोऽपि पदाक्रान्तस्तया निजमुखात् ततः अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्चित्त्वा निपातितः ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाशतत् प्रहर्षं च परं जग्मुः सकला देवता गणाः तुष्टुवुस्तां सुरादेवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो नन्द्रितुश्चाप्सरो गणाः। ओम इति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये महिषासुरवधो नाम तृतीयोऽध्यायः। चतुर्थोऽध्यायः ध्यानम्। ओम कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेत् दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामेः। ॐ ऋषिरुवाच शक्रादयः सुरगणान्यतीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टुवोः प्रणतिनं ऋषिरोधरान् सा वाग्भिः प्रहर्षपुलकोद्गमचारुदेहा देव्या यया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या कामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्या नताः स्म विदधातु शुभानि सानः यस्याः प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तुमलं बलं च सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु या श्रीः स्वयं सुकृतिनां भवनेषु लक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजना प्रभवश्च लज्जा तां त्वां नताः स्म परिपालय देवि विश्वं किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिवीर्यमसुरक्षयकारि भूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषैर्न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूता मव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहा शिवे पितृगणस्य च तृप्तिहेतु रुच्चार्यसे त्वमत एव जनः स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रतात्वमभ्यस्यसे सुनियतेन्द्रियतत्त्वसारेः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैर्विद्यासि सा भगवती परमा हि देवी शब्दात्मिका सुविमलर्घ्यजुषां निधाना मुद्गीतरम्यपदपाठवतां च साम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री मेधासि देवी विदिताखिल शास्त्रसार दुर्गासि दुर्ग भवसागर नौरसंगा।